नमस्ते स्नेहित श्रीराघवेन्द्रकवचम् कवचं श्रीराघवेन्द्रस्य यधीन्द्रस्य महात्मनः वक्ष्यामि गुरुवर्यस्य वाञ्छितार्थप्रदायकं ऋषिरस्य यन्दो नष्टु प्रकीर्तितं देवता श्रीराघवेन्द्र गुरुरिष्ठार्थसिद्धये अष्टोत्तरशतं जप्यं भक्तियुक्तेन चेतसा उद्यथ्रद्योधनद्योध ण्डविलसद्दण्डकमण्डलविराजितम् अभयज्ञानमुद्रक्षमाललोल कराम्बुजम् योगीन्द्रवन्द्यभदाब्जम् राघवेन्द्रगुरुम् भजे शिरो रक्षतु मे नित्यं राघवेद्रोऽकिलेष्ठतः फापाद्रिपाटने बद्रह केशान् रक्षतु मे सदा मुखं रक्षतु मे गुरुः हरिसेवालब्धः सर्वसम्पत्फलं ममावत् देवस्वभावोऽ मे दृशौ दत्तप्रदर्शकः इष्टप्रधानकल्पद्रुः श्रोत्रे श्रुत्यर्थबोधकः भव्यस्वरूपो मे हास्यं रक्षतु मे दुःखदूलसङ्घाग्निचर्यकः सुखधैर्यादिसुगुणो भ्रूवौ ममासत् ओष्टौ रक्षतु मे सर्वग्रहनिग्रहशक्तिमान् उपप्लवोदते सेतु धर्थान् रक्षतु मे सदा निरस्थदोषो मे पातु कपोलौ सर्वपालकः निरवध्यमहावेशः कण्ठं मे वतु सर्वदा कर्ण

ज्ञानादिरुद्धिकृत् स्तनौ रक्षतु मे नित्यम् शरीरावद्यहानिकृत् पुण्यवर्धनापादाब्ज अभिषेकजलसञ्चयः नाभिं रक्षतु मे पृष्ठं रक्षतु मे नित्यं तापत्रयविनाशकृत् कटिं मे रक्षतु सदा वन्द्य सत्पुत्रधायकः जगनं मे वतु सदा व्यङ्गस्वङ्गसमृद्धिकृत् गुह्यं रक्षतु मे पाप विनाशकृत् बथाघविध्वंसकर निजमूर्तिप्रदर्शकः मूर्तिमान्पद् गङ्गे रक्षतु मे नित्यम् श्रीमद्वमधावदनः विजयीन्द्रकराजोस्थ सुधीन्द्रवर سرب <applause> يا <applause> न का नवतु मे सर्वान् सर्वशास्त्रविशारदः श्रीशः प्राच्यां दिशि स धावत् स दक्षिणे धावतु मा समुपेक्षित प्रतीच्य मावतु प्रभुः वैराग्य। वाक्षाठव मुखांकितः। धोदिच्छा मावतु मां शापानुग्रहशक्तिमान् मान् निखिलेन्द्रियदोषाग्नो महानुग्रहकृद्गुरुः शोध्वं चावत् माष्टक्षरमनोदितम् आत्मात्मी आगराशिघ्नो मां रक्षतु विदिक्षु चतुर्णां च पुमातानां तु माम् नित्यं तत् सर्वसौख्यकृत् मध्याह्ने गम्य महिमा मां रक्षतु महायशः मृत सायाने मां सधावत् वेदिस्थ जीवी निशीते पातु परिमलो धच्छं तस्तु स धावत् राजचोरविषव्यादि यादौ वन्यामृगादिभिः मां सदा मां पातु चन्द्रिका व्याख्यकर्थ सुप्तौ हि तत्त्वकृत् मुक्तौ धा दुग्धाब्दी चन्द्रो वतु सदा न इति श्रीराघवेन्द्रस्य कवचम् पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्दनम् य इदं पठते नित्यम् वजेनापि मन्त्रितम् जहाति कुक्षिघान् रोघान् गुरुवर्यप्रसादत bang वृन्तावने सन्निहितमा विशिच्यायतविदी यन्त्रे मन्त्रक्षराण्यष्टौ विलिख्यात्र प्रतिष्ठितं षोडशैरुपचरैश्च सम्पू Let's take गुरो वृन्दावनान्तिके दीपम् संयोज्य विद्यावान् सभासु विजयी भवेत् राजचोरमहाव्याघ्र सर्पणाग्रादिपीडनात् खवचस्य प्रभावेण भक्तिं च वैराग्यं भुक्तिं मुक्तिं च शाश्वतीं सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः इति श्रीराघवेन्द्रकवचं सम्भु ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಅಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು